व्याख्या मुद्रां करसरसिजैः पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानः श्रीरमृतविशदैरंशभिप्लावयन्माम् आविर्भूयाद्दनगमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृतशौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृतशौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते एतस्मिन् महाभाष्यव्याख्याने। मान्याः साम्प्रतं महाभाष्यस्य षष्ठाध्यायस्य तृतीयपादस्य विचारः चलति। अद्य आन्महतः समानाधिकरणजातीययोः अथ च व्यष्टनः संख्यायामबहुव्रीह्यशीत्योः अथ च विभाषा चत्वारिंशत् प्रभृतौ सर्वेषाम् एतेषां सूत्राणां व्याख्यानं जायमानं वर्तते। आन्महतः समानाधिकरणजातीययोः इति सूत्रविषये काशिकाकारः व्याख्याति। समानाधिकरणे उत्तरपदे जातीये च प्रत्यये परतः महतः अर्थात् महत शब्दस्य आकारादेशः भवति। यदा महादेवा महाब्राह्मणः महाबाहुः महाबलः महाजातीयः। अत्र महांश्चासो देवः महांश्चासो ब्राह्मणः महान् चासो बाहुः महान् चासो बलः या महत् बलं यस्य। अत्र महाबाहु इत्यत्रापि बहुव्रीहि समासः। महान् बाहुः यस्य इति महाबाहुः महत् बलं यस्य इति महाबलः एवं महाजातीयः। अत्र सर्वत्र महत् शब्दस्य तत्र आकारान्तादेशे दीर्घे च कृते सति एते शब्दाः महादेवः महाब्राह्मणः महाबाहुः महाबलः महाजातीयः इत्येते प्रयोगाः सिद्धाः भवन्ति। समानाधिकरणजातीययोः इति किम् इति प्रश्नः। महतः पुत्रः महत्पुत्रः अत्र समानाधिकरणं नास्ति, अतएव अत्र न भवति। यतो यत्र षष्ठी तत्पुरुषः वर्तते। लक्षणोक्तत्वादेव अत्र न भविष्यति इति चेत् बहुव्रीहौ अपि न स्यात्। अर्थात् लक्षणोक्तत्वात् समानाधिकरण विषये न भवति इति चेत् बहुव्रीहो अपि न स्यात् इति प्रश्नः। यथा महाबाहु इति अर्थात् अत्र समानाधिकरण इत्यस्य ग्रहणं किमर्थं वर्तते। केवलं तत्र आन्महत इत्युच्यते समानाधिकरणजातीययोः इत्यनोच्यते तर्हि अत्र लक्षणोक्तत्वादेव न भविष्यति चेत् उच्यते बहुव्रीहो अपि न स्यात् महाबाहु इत्यत्र। तदर्थम् अत्र समानाधिकरणग्रहणम् आवश्यकं वर्तते, अतः समानाधिकरणं क्रियते। एवं अमहान् महान् सम्पन्ना महद्भूतश्चन्द्रमाः इत्यत्र गौणत्वात् महदर्थस्य अत्र आत्वं न भवति, अप्रधानत्वाभावात्। अतएव अत्र महद्भूतश्चन्द्रमः इति भवति, महद्भूतः इति भवति, महाभूतः इति न भवति इत्येवम् अत्र विचारितम्। एतस्मिन् विषये पदमञ्जर्यां न्यासे च भूयान् विचारः, किन्तु तत्र भाष्ये यतो हि विवेचनं करणीयमस्ति इत्युक्त्वा इति दिशा अत्र न किमपि उच्यते। अत्र एकं वार्तिकमपि वर्तते। महदात्ते घासकर विशिष्टेषूपसंख्यानं पुंवद्वचनं च सामानाधिकरणार्थम्। अर्थात् महदात्व विषये अत्र घासकर विशिष्टेषूपसंख्यानम् अत्र करणीयम्। अर्थात् षष्ठी तत्र समानाधिकरण भिन्न विषये अपि यत्र घास शब्दः कर शब्दः एते शब्दाः विशिष्ट शब्दः एते शब्दाः यदा उत्तरपदत्वेन भवन्ति तदा पुंवद्वचनम् अर्थात् पुंवद्भावो भवति
अथ च आत्ममपि भवति असमानाधिकरणार्थम् एतत् तत्र असमानाधिकरणं यथा महत्याघासः महती घासः महत्याः करः इति महाकरः महत्या विशिष्ट इति महाविशिष्टः अत्र संवद्भावो भवति अनेन वार्तिकेन अथ च आत्ममपि भवति अष्टनः कपाले हविष्युपसंख्यानम् तत्र अष्टशब्दस्यापि आत्मं भवति कपाले उत्तरपदे परे हविषि विषये अष्टाकपालं चरुन् निर्वपेत् अत्र अष्टाकपालम् इति चरोः संज्ञा वर्तते हविषिति किम् अष्टकपालं ब्राह्मणस्य अत्र अष्टकपालशब्दः अत्र हविषि नास्ति इति कृत्वा अत्र न प्रवर्तते आत्मं तेन अष्टकपाल इत्येव भवति गवि च युक्तेष्टनः उपसंज्ञानं कर्तव्यम् गविशब्दे उत्तरपदेपि अत्र अष्टन शब्दस्य आत्मं भवति अष्टागवेन शकटेन युक्त इति किम् अत्र युक्ते इति किम् अष्टगवं ब्राह्मणस्य अत्र अष्टागवेन अत्र अष्टभिः गोभिः युक्तः शकटः इति अष्टगवः शकटः एवं रूपेण तेन अष्टगवेन शकटेन इति एवं विग्रहः तस्य वर्तते अतः युक्तस्य शब्दस्य अत्र योजनात् अर्थे अत्र अष्टागवेन शकटेन इत्यत्र भवति किन्तु अष्टागवं ब्राह्मणस्य इति न भवति अत्र सूत्रे आत् महतः अत्र आत् इति तप्रकरणं कथं वर्तते तदा उच्यते तप्रकरणं विस्पष्टार्थं विस्पष्टार्थः विशेषणे स्पष्टार्थम् इति विस्पष्टार्थं तो एवं काशिका ग्रन्थे एतस्य सूत्रस्य विषये अत्र विचारः प्रवर्तितः अग्रे तावत् वयं पश्यामः तावत् भाष्यग्रन्थं भाष्यकारः एतद्विषये कथं व्याख्याति अत्र प्रश्नः भवति समानाधिकरणे उत्तरपदे जातीय प्रत्यये च परे अत्र महशब्दस्य आत्मं भवति अनेन सूत्रेण तर्हि अमहान् महान् सम्पन्न इति महद्भूतः अत्र महशब्दः वर्तते समानाधिकरणोऽपि वर्तते तर्हि कथम् अत्र महत् शब्दस्य अत्र आकारान्तादेशः न भवति अनेन सूत्रेण इति प्रश्नः जागर्ति एतद्विषये कैयटः अपि अत्र कथयति यत् महत् शब्दः भूत शब्दश्च एकस्मिन् अर्थे चन्द्रादौ वर्तते समानाधिकरण्यम् अस्ति अतः अत्र प्राप्यते अत्र नागेशः अपि किञ्चित् कथयति हि प्रकृतिविकृत्योः अभेदाध्यास विषये सुवर्णं कुण्डले भवतः इत्यादौ विकारस्य प्राधान्येन क्रियासम्बन्धो दृश्यते प्रकृतेस्तु गुणभावेन तथा प्रकृतेऽपि महदर्थस्य भवनकर्तृत्वेन प्राधान्यतः तस्य क्रियासम्बन्धात् महद्भूतशब्दयोः समानाधिकरण्यात् आत्मस्य प्राप्तिः वर्तते इति धिया अत्र प्रश्नः अत्र जातः एवं रूपेण भाष्यतात्पर्यं कैयट नागेशाभ्याम् अत्र दर्शितम् एतद्विषये अत्र विचार विषये अत्र श्लोक वार्तिकानि वार्तिकारेण अत्र उपात्तानि अन्य प्रकृतिरमहान् भूत प्रकृतौ महान् भवत्येव तस्मात् आत्मं न स्यात् पुंवत्तु कथं भवेदत्र इति कारिका वर्तते वार्तिककारिका अत्र भाष्यग्रन्थः अन्य प्रकृति अमहान् भूतः भूत प्रकृतौ महान् महत्येव अन्यः महान् अन्यः अमहान् अर्थात उभयोः अन्यत्वं वर्तते महान् अन्यः भवति अमहान् अन्यः भवति तो अन्यः महान् अन्यः अमहान् भूत प्रकृतौ वर्तते अर्थात अत भूत प्रकृते अर्थात भूत शब्दस्य या प्रकृतिः कारणम् अर्थः तस्मिन् विषये अत्र वर्तते महान् इति शब्दः अमहान् इति शब्दः तत्र तात्पर्यम् एवं भवति अर्थ प्रतिपादनाय शब्दोच्चारणात् शब्दस्य अर्थः अत्र भवति अतः शब्दस्य अर्थः अत्र कारणम् उच्यते एतस्य तात्पर्यम् एवम् अस्ति भूत शब्दार्थे एव अमहान् वर्तते अमहतः भूतेन समानाधिकरणं वर्तते
न तु महतः समानाधिकरणं वर्तते, समानाधिकरणं वर्तते किन्तु अमहतः, न तु महतः वर्तते। अत्र गृहीतः शब्दः वर्तते महत् शब्दः, तर्हि महतः समानाधिकरणं नास्ति, अमहतः समानाधिकरणं वर्तते। फलतः अत्र महत् शब्दस्य आत्मं न भवति। अमहान् महान् भवति, महान् अमहान्, अमहान् महान् भवति। अर्थात अत्र भूत शब्देन अत्र कर्तृत्वम् अमहत् शब्दस्य वर्तते, महत् शब्दस्य न वर्तते, अतः समानाधिकरणं नास्ति। महत् शब्द महत्येव वर्तते, न तु भूतार्थे वर्तते। कथं? च्युयि विषये हि प्रकृतिः कर्त्री भवति, न तु विकृतिः भवति। यथा संघी भवन्ति ब्राह्मणाः, पटी भवन्ति तन्तवः, अत्र प्रकृति संख्याश्रयं वचनं दृश्यते, न तु विकृति संख्याश्रयम्। ब्राह्मणाः संघी भवन्ति, अत्र प्रकृतिः ब्राह्मणः, तस्य अत्र प्रकृतिः तत्र प्रकृति संख्या वर्तते, बहुत्व संख्या, तदाश्रयम् अत्र ब्राह्मणः इत्यत्र संघी भवन्ति इत्यत्रापि। एवं तन्तवः पटी भवन्ति, अत्र तन्तवः प्रकृतिः भवति, विकृतिः भवति पटः। अत्र तन्तवः अत्र कर्तृत्वं तन्तुषु वर्तते, न तु तत्र पटीषु। अतः विकृति संख्याश्रयणं न भवति, अत्र प्रकृति संख्याश्रयणमेव भवति सर्वत्र। तथा आत्मं सम्पद्यते तद्भवति प्रकृत्याश्रयः प्रथमपुरुषः भवति, न तु विकृत्याश्रयः मध्यमः पुरुषः भवति। एवं रूपेण अत्र अतएव अत्र महत् शब्दः अत्र अप्रधानत्वात् तत्र आत्मं न भवति। ततः एवमेव तत्र भूत इत्यत्र निष्ठा प्रत्ययः भवनक्रियायाः कर्तरि वर्तते, अहमति उत्पन्नः, न तु विकारे महति वर्तते। तो एवं अत्र स्वरूपम् एतस्य वर्तते। तस्मात् आत्मन, तस्मात् अत्र महत् शब्दस्य अप्रधानत्वात् गौडत्वात् तत्र आत्मं न भवति। तर्हि पुंवत्तु कथं भवेदत्र? पुंवद्भावः तर्हि न प्राप्नोति। अमहति महति सम्पन्न इति महद्भूता ब्राह्मणी, अत्र पुंवद्भावस्य स्थितिः कथं स्यात् इति प्रश्नः जागर्ति। एतद्विषये अत्र भाष्यकारः कथयति, एवं तर्हि अमहति महान् इति वृत्तस्तद्वाची चात्रभूत शब्दोऽयम्। अमहति हि यत् महत् शब्दः वर्तते तद्वाची अत्र भूत शब्दः अयं प्रयुज्यते। किं वाची? महद्वाची अत्र भूत शब्दः प्रवर्तते। अमहति हि यः महत् शब्दः वर्तते तद्वाची भूत शब्दः अत्र प्रयुज्यते। तर्हि किं वाची प्रयुज्यते? तद्वाची भूत शब्दः, तद्वाची नाम किं वाची? महद्वाची वर्तते। कैयटः अत्र कथयति, अयं हि भावः च्यन्तः अत्र महत् शब्दः। महत् शब्दः च्यु प्रत्ययान्तः वर्तते। च्यु प्रत्ययश्च प्रकृतिः विकार रूपताम् आपद्यमाना विवक्षते। च्यु प्रत्ययस्य या प्रकृतिः सा विकार रूपताम् आपद्यमाना तत्र विवक्षते। तदा तस्मात् तस्याः प्रकृतेः अत्र च्यु प्रत्ययः भवति। परिणाम विषयत्वात् च्यु प्रत्ययस्य यदा च एकः अर्थः प्रकृति विकारात्मकतया आश्रियते तदा परिणाम व्यवहारः भवति। यथा अत्र एकम् उदाहरणम् अत्र कैयटः प्रयच्छति। जहद्धर्मान्तरं पूर्वम् उपादत्ते यदा परं तत्त्वात् अप्रच्युतो धर्मी परिणामः स उच्यते। अर्थात धर्मान्तरं जहत् यदा पूर्वम् उपादत्ते, अर्थात परम यदा परम धर्म तत्र यदा धर्मान्तरं जहत् अन्य धर्मं त्यजन् पूर्वम् उपात्ते, पूर्वं धर्मम् उपात्ते आश्रयणोति। यदा यदा परम यदा उत्तरावस्था पूर्वावस्था नाश्रीयते तदा च्वेः अभावात् तन्तवः भवन्ति पटो भवति इति तत्र उक्तं वर्तते। तो तत्वात् अप्रचितो धर्मी, तो तत्वात् सुवर्णादि स्वरूपात् अप्रच्युतः अत्यजन सह धर्मी परिणामः स उच्यते। यदा सुवर्णस्य कुण्डलं भवति, सुवर्णेन कुण्डलं क्रियते, अत्र तत्वात् प्रकृतेः सुवर्णात् अप्रच्युतः अत्यक्तः
धर्मी कुंडलादिकं परिणामः भवति सुवर्णस्य इति तात्पर्यम् उच्यते। यदा तु उत्तरावस्था पूर्वावस्था वा नाश्रियते उभयोराश्रयेण भवति तदा च्यु प्रत्ययोऽपि न भवति। यथा तन्तवः भवन्ति पटो भवति, अत्र तन्तवः भवन्ति इति भिन्नं स्वरूपं, पटः भवति इति भिन्नं स्वरूपं वर्तते। एतस्य विषयेपि अत्र भर्तृहरिणा कथितं वर्तते। पूर्वावस्थाम् अविजिहत् सम्पृशन् धर्ममुत्तरं सम्मूर्छित इवार्थात्मा जायमानः विधीयते। यह पूर्वावस्थाम् अविजिहत्, पूर्वावस्थाम् अत्यजन्, उत्तरं धर्मं संस्पृशन्, उत्तरं धर्मं संस्पृशन् स्वीकुर्वन् इव सम्मूर्छितः अर्थात्मा, सम्मूर्छितः अर्थात्मा अर्थस्वरूपं जायमानः इव अभिधीयते, जायमानः उत्पद्यमानः इव अभिधीयते कथ्यते इत्यर्थः। तो एवं अत्र पूर्वावस्थां पूर्वां कारणावस्थाम् अविजिहत् अत्यजन् अवस्था विशेष रूपम आसादयन सम्मूर्छितः इव उभय रूपतया अध्यवसीयमानः, अध्यवसीयमानः अर्थात उत्पद्यमानः जायमानः अर्थात्मा अत्र चि प्रत्ययान्तेन कथ्यते इति तात्पर्यं तस्य। तस्मात् सिद्ध्यति पुंवत्, तस्मात् पुंवद्भावः अत्र सिद्ध्यति। यद्येवम् आत्ममपि प्राप्नोति, यथा तत्र पुंवद्भावः तथैव आत्ममपि स्यात्। महद्भूतश्चन्द्रमा इत्यादौ उदते निवर्त्यम् आत्मं तु मन्यते, आत्ममपि प्राप्नोति, तदा उच्यते नैष दोषः। कथम् आत्मं न भवति इति विषये अत्र पुनः भाष्यकारः अत्र कथयति। यस्तु महतः प्रतिपदं समास उक्तस्तदाश्रयं हि आत्मं कर्तव्यं मन्यन्ते न लक्षणेन लक्षणोक्तश्चायम्। अर्थात अत्र एका परिभाषा वर्तते। लक्षण प्रतिपदोक्तयोः प्रतिपदोक्तस्यैव ग्रहणम्, प्रतिपदोक्तयोः लक्षण प्रतिपदोक्तस्यैव ग्रहणं भवति। तो प्रतिपदं यः समासः विहितः तस्य अत्र ग्रहणं भवति। अत्र महत् शब्दः मान महतः समानाधिकरण इति सूत्रे या महत् शब्दः सः प्रतिपदोक्त महत् शब्दः स्वीकृतः वर्तते। अत्र यः महत् सदा लाक्षणिकः वर्तते। अतः लक्षण प्रतिपदोक्तस्य विग्रहणम् इति नियमस्य आश्रयात् अत्र तु ग्रहणं भवति, तेन किन्तु तत्र न भवति। अर्थात् महत् शब्दस्य गौडत्वात् आश्रयणमत्र आत्मार्थं न क्रियते इत्यर्थः। अतएव अत्र कैयटः अपि कथयति सन्महत् इति प्रतिपदोक्त समासस्य इह ग्रहणात् महद्भूतः इत्यत्र तु पुगति प्रातः इति लाक्षणिकः समासः, अतः अत्र आत्मं न भवति इत्यर्थः। इहापि तर्हि न प्राप्नोति महान् बाहु अस्य महाबाहु इति, यतोहि अत्रैव तथैव रूपं वर्तते। तदा उच्यते शेषवचनात् तु योऽसौ प्रत्यारम्भात् कृतो बहुव्रीः तस्मात् सिद्ध्यति तस्मिन्। अर्थात यतोहि शेषो बहुव्रीहि इति सिद्धे पुनः यत् अनेक मन्य पदार्थ इति सूत्रं कथितं वर्तते तेन ज्ञायते प्रतिपदोक्तं तत्र भवति, प्रतिपदोक्तस्यैव ग्रहणं भवति, लाक्षणिकस्य ग्रहणं न भवति, अनेन सिद्ध्यति इति तात्पर्यं वर्तते भगवता भाष्यकारस्य। शेषवचनात् इत्यस्य निरूपणमपि कैयटः करोति, कथयति शेषग्रहणम् अन्य पदार्थ ग्रहणं वा कर्तव्यम्। अर्थात् शेषग्रहणं वा स्यात् अन्य पदार्थ ग्रहणं वा स्यात्, अन्यतेरणैव कार्यस्य सत्त्वात्। किन्तु अत्र शेषो बहुव्रीहि इति सूत्रे शेष इति कृतमपि वर्तते। अनेकमन्य पदार्थ इत्यत्र अनेक पदस्यापि उल्लेखः वर्तते। तर्हि अनयोः पदयोः कथम् अत्र प्रयोजनं सिद्ध्यति इति विषये अत्र कैयटः कथयति शेषग्रहणम् अन्य पदार्थ ग्रहणं वा कर्तव्यम् अंतरेण इष्टस्य लाभात्। अर्थात उभयोः कस्यचित् एकस्यापि ग्रहणकार्यं सिद्ध्यति, उभयोः उपदानं तु पुनः विधानार्थं वर्तते। पुनः विधानाच्च प्रतिपदोक्त बहुव्रीहिर्भवति इत्यर्थः, अन्यं नोत्पद्यते तात्पर्यम्। अग्रे तावत् उच्यते प्रधानतो यतो वृत्तिः।
प्रधानतो यतो वृत्ति अथवा गौणमुख्योर मुख्ये कार्य संप्रत्या भवति तथा गौरनुबंध्या अजो अजः अग्निशोमीयः अत्र वाहिकः अनुबध्यते अत्र अर्थात वाहिका न अनुबध्यते अत्र तो गौ साक्षात् एव बध्यते गौणमुख्यो मुख्य कार्य संप्रत्यात् मुख्य अत्र गौ साक्षात् गौ भवति न तु अत्र वाहिका भवति। कथं तर्हि वाहिके वृद्ध्यात्वे भवतः गौस्तिष्ठति गाम आनयति अयं प्रयोगः कथं जायते तदा उच्यते अर्थाश्रये एतदं भवति अर्थाश्रयम् आदाय यदि शब्दाश्रयं शब्दमात्रे तद्भवति तर्हि शब्दाश्रये च वृद्ध्यात्वे केवलं वृद्धिः आत्मं च भवति अन्यत् किमपि न भवितुमर्हति इति अनेन रूपेण अत्र प्रतिपादितमस्ति। अत्रापि कैयटग्रन्थे नागेशग्रन्थे च भूयान् विचारः वर्तते अधिकः विचारः वर्तते किन्तु सः विचारः अस्माभिः अत्र नोच्यते यतोहि तस्य स्वतन्त्रेण अध्ययनं तत्र जिज्ञासुभिः कार्यम् इति कृत्वा अत्र त्यज्यते यतोहि तस्य अनयः एव अत्र स्वरूपविशेषः अन्यः एव स्वरूपविशेषः अत्र प्रतिपादितः वर्तते उभाभ्याम्। अग्रे तावत् अत्र वार्तिकग्रन्थः वर्तते महदात्ते घासकर विशिष्टेषु उपसंख्यानं पुंवत वचनं चा सामानाधिकरणार्थम् अर्थात महतः शब्दस्य आत्मविषये यत्र सामानाधिकरणं नास्ति तत्रापि घास शब्दे कर शब्दे विशिष्ट शब्दे उत्तरपदे परे अत्र महत् शब्दस्य आत्मं भवति अथ च पुंवत् भावोऽपि भवति अतएव अत्र उक्तम् असमानाधिकरणार्थं यत्र सामानाधिकरणं नास्ति अर्थात यत्र द्वितीया तृतीया चतुर्थी पंचमी षष्ठी सप्तमी एते तत्पुरुष समासः भवन्ति न तु केवलं कर्मधारया तत्रैव एतस्य प्रवृत्तिः वर्तते यथा महत्या घासः महाघासः महत्याः करः महाकरः महत्या विशिष्ट महाविशिष्ट अत्र सर्वत्र तत्पुरुष समासः वर्तते किन्तु अत्र स्वरूपं तथा प्रवर्तते एव। एवमेव अग्रे अपरमपि एकं वार्तिकं वर्तते अष्टनाः कपाले हविषि अष्टनाः शब्दस्यापि आत्मं भवति कपाले शब्दे उत्तरपदे हविषि प्रतिपाद्यते यदा सः शब्दः हविर्वाचकः भवेत् अतएव अष्टनाः कपाले हविषु उपसंख्यानं कर्तव्यम् अष्टाकपालः हविषि इति किमर्थम् अष्टाकपालं ब्राह्मणस्य अत्र अष्टाकपाल शब्दः अत्र तस्य अविधेयं हविः नास्ति तत्र न प्रवर्तते अत्र समाहारद्विगु अष्टानां कपालानां समाहारः इति अष्टाकपालं पात्रादिभ्यः प्रतिषेधः अत्र स्थित्वं न भवति अन्यथा अत्र अकारान्तोत्तरपददिगु स्त्रियामिष्टा इत्यनेन अत्र स्त्रीलिङ्गत्वं स्यात् किन्तु अत्र पात्रादिभ्यः प्रतिषेधः इत्यनेन तत्र प्रतिषेधः भवति गवि च युक्ते उपसंख्यानं कर्तव्यम् अष्टागवेन शक्तेन अष्टाभिः गोभिः युक्तः शकटः तेन अष्टागवेन शक्तेन युक्त इति किमर्थम् अष्टगवं ब्राह्मणस्य अत्र युक्तशब्दः नास्ति अतः अत्र अष्टगवम् इत्यत्र अष्टन शब्दस्य आत्मं भवति एवं एतानि चत्वारि श्लोकवार्तिकानि यत्र पठितानि सन्ति अन्यप्रकृतिरमहान् भूतप्रकृतो महान् महत्येव तस्मादात्मं न स्यात् पुंवत्तु कथं भवेत् तत्र अमहति महान् वृत्तस्तद्वाची चात्रभूतशब्दोऽयं तस्मात् सिद्ध्यति पुंवन् निवर्त्यमानं तु मन्यन्ते यस्तु महतः प्रतिपदं समास उक्तः सदाश्रयं हि आत्मं कर्तव्यं मन्यन्ते निलक्षणे लक्षणोक्ताश्चायं शेषवचनात्तु योऽसौ प्रत्यारम्भात् कृतो बहुव्रीहि तस्मात् सिद्ध्यति तस्मिन् प्रधानतो वा यतो वृत्तिः। तो एवं रूपेण एतस्य सूत्रस्य विषये अत्र शोभनः विचारः भगवता भाष्यकारेण कृतः वर्तते। अग्रे तावत् सूत्रद्वयमादाय विचारः प्रवृत्तः। प्रथमं सूत्रं वर्तते द्व्यशना संख्याया म बहुव्रीह्यशेत्य
अपरम सूत्रम वर्तते विभाषा चत्वारिंशत् प्रवृतौ सर्वेषाम् इति सूत्रद्वयमादाय अत्र भाष्य ग्रन्थः वर्तते। किन्तु काशिका ग्रन्थे एते उभेपि सूत्रे अत्र पृथक् व्याख्याते वर्तेते। अत्र उत प्रथमं यथा अत्र व्यश्चनः संख्याम बहुरीह शीत्यो इति सूत्रस्य तात्पर्यं विचारयन् अत्र काशिकाकारः कथयति कि द्विशब्दः अष्टन शब्दः इत्येतयोः आकारादेशः भवति, अर्थात् आकारान्तादेशः भवति कदा संख्यायाम् उत्तरपदे संख्यावाचिनि उत्तरपदे परे अबहुव्रीहि शीत्योः अर्थात् बहुव्रीहि समासे अशीति शब्दं परित्यज्य यथा द्वादश द्वौ च दश इति द्वादश, द्वौ च विंशतिश्च इति द्वाविंशतिः, द्वौ च त्रिंशच्च इति द्वात्रिंशत्, अष्टौ च दश इति अष्टादश, अष्टौ च विंशतिः इति अष्टाविंशतिः, अष्टौ च त्रिंशच्च इति अष्टात्रिंशत्। एवं अत्र वर्तते। द्व्यश्चनः इति किं? द्विशब्दस्य अष्टन शब्दस्य वात्वं भवति। अत्र पञ्चदश इति शब्दः वर्तते, पञ्च च दश इति पञ्चदश। अत्र कथं न भवति? उच्यते संज्ञायां क्षम्यताम्, अत्र पञ्चदश इति पञ्चन शब्दः वर्तते। दष्टन इति न क्रियते, केवलं संख्याम् अवृह्य शीत्यो इति क्रियते, तथा अत्रापि पञ्चादश इति अनिष्टं रूपं स्यात्। अतएव अत्र द्व्यष्टनः इति उच्यते। संख्यायाम् इति किं? संख्या इति कथं वर्तते? अत्र संख्या द्विशब्दः शब्दस्य संख्यायाम् उत्तरपदे परे संख्यावाची शब्दः उत्तरपदे भवेत्। अत्र द्वैमातुरः, द्वैमातुरः इत्यत्र द्वौ मातरौ यस्य सः द्वैमातुरः। एवं अष्टमातुरः, अष्टौ मातरः सन्ति, अस्य इति अष्टमातुरः भवति। अत्र द्वैमातुरः अष्टमातुरः। अत्र संख्यावाची उत्तरपदे नास्ति, अतः अत्र न प्रवर्तते। एवं अत्र एते प्रयोगाः दत्ताः सन्ति। द्वादश, द्वाविंशतिः, द्वात्रिंशत्, अष्टादश, अष्टाविंशतिः, अष्टात्रिंशत्। द्व्यष्टनः इति किं? पञ्चदश। संख्यायाम् इति किं? द्वैमातुरः, अष्टमातुरः, अवव्रीह्य शीत्यो इति किमर्थं? द्वित्राः, द्विदशाः, द्व्यशीतिः एते शब्दाः वर्तन्ते। एते अत्र सर्वत्र द्विशब्दस्य तत्र क्षमताम्। तो अत्र एवं रूपेण एतस्य सिद्धिः भवति। बहुव्रीह्य शीत्यो इति किं? द्वित्राः, द्विदशाः, द्व्यशीतिः। अत्र न कार्यं जायते। तो एवं एतत्सूत्रस्य व्याख्यानं वर्तते। अग्रे तावत् तत्रैव प्राक्शतम् इति वक्तव्यम्। एक शब्दात् शतं यावत् तथा भवति। द्विशतं, द्विसहस्रम्, अष्टशतम्, अष्टसहस्रम् एतेषामपि ग्रहणं भवति, अर्थात् अत्रापि न भवति। अग्रे तावत् सूत्रं वर्तते विभाषा चत्वारिंशत् प्रभृतौ सर्वेषाम्। यतोहि सूत्रद्वयमादाय भाष्यविचारः इति कृत्वा काशिकादृष्ट्यापि सूत्रद्वयस्य विषये विचारः क्रियते। प्रथमं सूत्रं तु सञ्जातं द्व्यष्टनासङ्ख्यायाम् अवृह्य शीत्यो इति। अपरं सूत्रं वर्तते विभाषा चत्वारिंशत् प्रभृतौ सर्वेषाम्। चत्वारिंशत् प्रभृतौ संख्यायाम् उत्तरपदे अबहुव्रीह्य शीत्यो सर्वेषां द्व्यष्टन त्रि अर्थात् द्विशब्दः, अष्टन शब्दः, त्रिशब्दः इत्येषां यदुक्तं यद् तद् विभाषा भवति। विकल्पेन द्वाचत्वारिंशत् भवति, द्विचत्वारिंशत्, द्वात्रिंशत् इति भवति, द्वात्रिंशत् इति भवति। तो एवं अत्र प्रयोगः अपि दत्तः वर्तते। द्विचत्वारिंशत्, द्वाचत्वारिंशत्, त्रिपञ्चाशत्, त्रयः पञ्चाशत्, अष्टपञ्चाशत्, अष्टापञ्चाशत् इति रूपद्वयं भवति। सर्वेषां ग्रहणं त्रायणं यथा स्यात्। प्राक्शतात् इत्येव द्विशतम्, अष्टशतं, त्रिशतं,
एवं उदाहरणमपि भगवता भाष्यकारेण अत्र दत्तम्। अधुना वयं भाष्यदृष्ट्या सूत्रद्वयस्य व्याख्यानं कुर्मः। द्यष्टनः संख्याम् अवृह्य शीत्योः इति सूत्रविषये अत्र भाष्यकारः केवलम् एतमेव उक्तवान्, प्राक् शतात् इति वक्तव्यः। प्राक् शतात्, शतशब्दात् प्राक् एतत् सूत्रस्य प्रवृत्तिः भवति। तेन किम् आयातं? 200, 800, 2,000, 8,000 इत्यत्र आत्मो न भवति इत्येव तात्पर्यम् अत्र अष्टाबहुरीय शीत्यो इति सूत्रस्य। अग्रे तावत् विभाषा 40 प्रभृतौ सर्वेषाम् इति यत् सूत्रं वर्तते, तत्र सर्वेषां ग्रहणं किमर्थं वर्तते इति प्रश्नः जायते। तदा उच्यते 40 प्रभृतौ, अर्थात् 40 शब्दप्रयोगः यस्मिन् सूत्रे वर्तते तत् सूत्रं 40 प्रभृतौ, तत् 40 इत्यवस्था पूर्वम् अत्र कार्यविधानार्थं सर्वेषां ग्रहणं किमर्थं? 40 प्रभृतौ, 40, 50, 60 इत्यादि शब्देषु विषये सर्वेषां ग्रहणं। सर्वेषां ग्रहणं नाम सर्वेषां विभाषा यथा स्यात्, अतएव सर्वेषां ग्रहणं क्रियते। तेन द्यष्टनः त्रिश्च, द्विशब्दस्य, अष्टन शब्दस्य, त्रिशब्दस्य सर्वत्र कार्य त्रिशब्दे अत्र त्रयः देशाः, द्विशब्दे अष्टन शब्दे अत्र आत्मम् एवं एतानि सर्वाणि कार्याणि भवन्ति। प्रश्नः भवति नैतदस्ति प्रयोजनम्, एतस्य तु प्रयोजनमेव नास्ति, किमर्थमिदम् उच्यतं? कथं प्रकृतो द्यष्टनोः ग्रहणम् अनुवर्तिष्यते? पूर्वसूत्रात् अत्र द्विशब्दस्य अष्टन शब्दस्य ग्रहणं स्वयमेव स्यात्, अतः सूत्रे अत्र ग्रहणं न करणीयम् इति कश्चन प्रश्नः वर्तते। अतः प्रकृतं द्वष्टनो ग्रहणम् अनुवर्तिष्यते। यदि तत् अनुवर्तते त्रयश्चेति द्वष्टनोरपि त्रयश्चादेशः प्राप्नोति। अत्र एते आदेशाः प्राप्नुवन्ति, उच्यते नैष दोषः। सर्वे एव तत्र शास्त्रविषयम् एव कथयिष्यन्ति। एतद्विषये उच्यते यत् प्रकृतं द्वष्टनोर्ग्रहणम् अनुवर्तते। अत्रापि द्विशब्दस्य अष्टन शब्दस्यापि ग्रहणं द्वष्टनः इत्यस्मात् सूत्रात् अत्र अनुवर्तते। यदि तत् अनुवर्तते तेन त्रयस्तः इति द्वष्टनोश्च, अर्थात् त्रयस् आदेशः, द्विशब्दे अष्टन शब्दे च आत्मम् इति अत्र सर्वमपि कार्यं भवति। अष्टनोरपि त्रयश्चादेशः प्राप्नोति, किन्तु किं स्यात् अत्र? अष्टनापि त्रयः इति सूत्रेण त्रयादेशः प्राप्नुयात्, तदा दोषः भवति। उच्यते नैष दोषः। मण्डूक गतयो अधिकारः, अर्थात् मण्डूकं तत्र आदाय तत्र अधिकारः वर्तन्ते, तथा तत्र दोषः अत्र न भविष्यति। एवं उच्यते यदि तदनुवर्ते त्रयस्त्रयश्च द्वष्टनोरपि त्रयस्त्रयादेशः प्राप्नोति, उच्यते नैष दोषः। मण्डूकगतयो अधिकारः, अधिकारः कथं वर्तते? मण्डूकगतयः अपि अधिकारः भवन्ति। यथा मण्डूकः उत्प्लुत्य अग्रे गच्छति, तथैव अत्र अधिकारः अपि मध्ये कतिचित् सूत्राणि, कानिचित् सूत्राणि परित्यज्य अग्रे तत्र प्रवर्तते। यदि तदनुवर्तते त्रयसादेः द्वष्टनोश्च अति द्वष्टनोः अपि अत्र तयादेशः अपि प्राप्नोति, उच्यते अयं दोषः, अत्र दोषः नास्ति। मण्डूकगतयो अधिकारः, मण्डूकवत् अधिकाराः भवन्ति। एवम् अग्रे अत्र उच्यते अत्रैव नैष दोषः मण्डूकते अधिकारः भवति। कथं मण्डूकते अधिकारः भवन्ति? तद् यथा मण्डूकाः उत्प्लुत्य गच्छन्ति तदवत् अधिकाराः अपि मध्ये मध्ये किमपि सूत्रं परित्यज्य अग्रे तत्र जायन्ते। अथवा एतस्मिन् विषये भिन्नः विचारः भवितुमर्हति। कः विचारः? अथवा एकयोगः करिष्यते। कः एकयोगः? द्वष्टनः संख्यायाम् अबहुरीयशीत्योः त्रयः इति एकः योगः स्यात्। अपरः योगः स्यात् विभाषा 40 प्रभृतौ सर्वेषाम्
विभाषा चत्वारिंशत् प्रवृत्तौ सर्वेषाम् इति एकः योगः। यतो हि एक योगे अनुवृत्तिर्न भवति, अथवा उभयं निवृत्तं तदपेक्षिष्यामहे, अथवा उभयं निवृत्तम्, उभयोपि आवश्यकता नास्ति। भवति क्रिया अत्र आत्मत्रयस्य आदेशकर्तृकर्तृत्वस्यापि दोषं करिष्यति। तो इत्थम् एतस्यापि सूत्रस्य विचारः व्याख्यानं च अत्र सम्पन्नम्, अत्रैव विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारतम्।